ओम श्री गुरुभ्यो नमः। अद्य व्याख्यानस्य विषयो वर्तते प्राचीन संस्कृत गद्य काव्यानि। पूर्णं यस्य समस्तमेव भुवने कर्तव्यपुञ्जं स्वकम् येनाकारि समुज्ज्वलं स्वतपसा वंशद्वयं जीवने आदर्शं बुधपुङ्गवं निजकुला चारस्य संरक्षकम् लोकाचार सुधारकं परगुरुं तं दीनबन्धुं भजे तं दीनबन्धुं भजे। मान्याः, अद्य व्याख्यानस्य विषयो वर्तते प्राचीन संस्कृत गद्य काव्यानि। अस्मिन् व्याख्याने भवतां समेषां हार्दं स्वागतं व्याहरामि। सर्वप्रथमं प्रतिपाद्य विषय वस्तु संदर्भे चर्चा भवेत्। तत्र यथा भवान् पश्यति अत्र अष्टप्रभागेषु इयं व्याख्यानसरणिः वर्तते। तत्र प्रथमः प्रभागः अस्ति यत्र चर्चा विषयवस्तुरूपे भवति। प्रस्तावना, कक्षायाः प्रयोजनं, गद्यस्य जनसामान्यनिमित्तम् उपादेयत्वं किम् अस्ति इति, गद्यशिक्षणस्य औचित्यं किम् अस्ति, गद्यशिक्षणविधयः के भवन्ति। अपि च द्वितीय प्रभागे गद्यस्य व्युत्पत्तिः, गद्यकाव्यस्य उत्पत्तिः, गद्यकाव्यस्य विकासः कथम् अभवत्। तृतीय प्रभागे ये विषयवस्तुरूपे वर्तन्ते तेषां सन्दर्भे अस्ति गद्यस्य स्वरूपं किम् अस्ति, गद्यकाव्यस्य भेदानां परिगणनं कथं भवति। चतुर्थे प्रभागे विविध ग्रंथेषु गद्य लेखन शैली कीदृशी अस्ति एतत् संदर्भे चर्चा वर्तते खलु। पंचमे प्रभागे वैदिक पौराणिक गद्य पौराणिकयोः तुलना कथं भवेत्, तत्र निकषरूपे किम् अस्ति एतत् संदर्भे चर्चा अस्ति। अपि च षष्ठे प्रभागे तकनीकदृशा शोध संभावना द्वारं कथम् अन्वेषयितुं शक्यते तत् संदर्भे चर्चा अस्ति। तत्रैव सप्तमे प्रभागे वयं चर्चां कुर्मः यत् केन प्रकारेण एषा या कक्षा अस्ति तदाश्रित्य किञ्चित् कार्यं कर्तुं शक्यते। गद्य विषये किञ्चित् नावीन्यं प्रस्तुतुं शक्यते। तकनीक माध्यमेन एतत् उपयुज्य किमपि कार्यं कर्तुं शक्यते, शोधकार्यं कर्तुं शक्यते इति सर्वं सप्तमे प्रभागे अस्ति। अष्टमे प्रभागे भवदीय प्रश्नोत्तराणाम् अन्वितिः अस्ति। तत्र भवन्तः प्रश्नानाम् उपस्थापनं कर्तुं शक्नुमः। अस्तु, तावत्। नेक्स्ट प्रथमः प्रभागः। नेक्स्ट प्रथमे प्रभागे प्रस्तावना अस्ति। नेक्स्ट तत्र आदौ एव द्रष्टुं शक्यते यत् काव्यं द्विधा विभज्यते सामान्यतया।
पद्यमयं काव्यं गद्यमयं काव्यं। तत्र आदिमः ग्रन्थः भवति ऋग्वेद रूप ग्रन्थः। ऋग्वेद संहिता आदौ एव समागच्छति। तत्र ऋग्वेद भारती पद्यस्य आहार्यं उरीकृत्य अस्मत् पुरतः समागच्छति। तत्रैव यजुर्वेदे उपनिषत्सु सूत्रग्रन्थेषु गद्यप्रयोगो दृश्यते। न केवलम् अत्रैव एतेषु ग्रन्थेषु एव, अपि च सूत्रग्रन्थे पातंजलि महाभाष्ये, शावर भाष्ये, शारीरक भाष्ये, अपि च विविध दार्शनिक ग्रंथेषु तत्तत् आचार्य द्वारा गद्य प्रयोगो विहितः। नेक्स्ट, एवं प्रकारेण साहित्य जगति द्विधा शैली दृश्यते गद्य प्रयोगस्य। प्रथमा अस्ति नैसर्गिकी शैली अस्ति, मूलतया पंचतंत्र सुखसप्तति प्रभृति ग्रंथाः अत्र द्रष्टुं शक्यते। द्वितीया अस्ति कृत्रिमा अलंकृता शैली, सुबन्धुः, दण्डी, बाण प्रभृति आचार्याः स्वकीय ग्रंथानां प्रणयनम् अस्यां शैल्याम् एव कृतवन्तः आचार्याः। उभयत्र मूलतया लोककथा द्वारा एव गद्यस्य उत्पत्तिः इति स्वीकर्तुं शक्यते। उभयत्र लोककथायां या काचित् भवति तत्सर्वं तत्र द्रष्टुं शक्यते। लोककथा द्वारा मूलतया मनोरंजन पूर्वकं त्रिविध मुक्ति निमित्तं जनाः प्रयत्नं कुर्वन्ति। मूलतया अस्मिन् जीवने त्रिविध मुक्तिः एव मूलभूत कारण रूपे भवति अस्मज्जीवनस्य। यतोहि तत्र अन्ते आनन्दस्य प्राप्तिः कथं भवितुम् अर्हति इति एव मूलभूत उद्देश्य रूपे भवति। एतत् संदर्भे एव द्रष्टुं शक्यते यत् आजीवनम् आध्यात्मिकम्, आधिदैविकम्, आधिभौतिकम्, आधिदैविकं च दुःखानि भवन्ति। तानि दुःखानि कथं अपनेतुं शक्यन्ते तदर्थम् एव यतमानाः भवन्ति जनाः। मानव सभ्यतायाः आदितः आरभ्य समसामयिक तकनीकी युगेपि जनाः केन प्रकारेण दुःख विनिर्मुक्तिपूर्वकम् आनन्दस्य प्राप्तिं कर्तुं शक्नुवन्ति इति अत्र आरेखचित्रद्वारा द्रष्टुं शक्यते। यदि अस्मत् मनीषिणां मतं, मनीषिणां व्यक्तित्वं, कृतित्वं यदि पश्यामश्चेत् तत्रापि आनन्दमयं जीवनं कथं स्यादिति प्रारम्भतः एव नासदीय सूक्त आरभ्य अद्यावधि यत्र कुत्रचित् लेखनं भवति गद्यद्वारा अथवा पद्यद्वारा तत्र द्रष्टुं शक्यते। किन्तु कालान्तरे एका नवीना विधा तत्र दृश्यते। तत्र आचार्यः बाणभट्टः कथयति, सामान्य रूपे गद्य प्रयोगः यथा स्यात्, किन्तु उत्तमः गद्य प्रयोगः केवलम् अस्मत् ग्रन्थेषु एव द्रष्टुं शक्यते। तत्र उदाहरण रूपे, तत्र निकष रूपे स कथयति,
नवोर्थो जातिरग्राम्या श्लेषो क्लिष्टस्फुटोरसः विकटबन्ध विकटाक्षरबन्धश्च कृत्स्नमेकत्रलभम्। बाणभट्ट विरचिते हर्षचरिते अष्टमे उच्छ्वासे एतस्य वर्णनं वर्तते खलु। तत्र निकषरूपे किम् अस्ति? पदम् एवं स्यात् यत् नवीनम् अर्थं जनयेत्, तत्र मौलिकता स्यात्, तत्र स्वभावोक्ति स्यात्, श्लिष्ट पदावली स्यात्, श्लेषयुतानि अक्लिष्ट पदानि स्युः, तत्र रसाभिव्यक्तिः स्पष्टतया स्यात्, समस्त पदजन्य विकटाक्षर बन्धः स्यात्। किंतु अन्यत्र सर्वत्र एकत्रैव एतानि सर्वाणि दुर्लभ तत्वानि न भवन्ति, किंतु बाण कृतिषु एतत् द्रष्टुं शक्यते एकत्रैव। अस्तु, सम्प्रति चर्चा अस्ति गद्य काव्य शिक्षण कक्षायाः, अस्याः कक्षायाः किं प्रयोजनं, किमर्थं वयं गद्य काव्य शिक्षणं कुर्मः अथवा अध्ययनं कुर्मः? तो हि उच्यते प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। तर्हि कथयितुं शक्यते सामान्य रूपे गद्य विषये ज्ञानं यथा स्यात्, संस्कृत गद्य काव्ये निहित निधीनाम् अवबोधो यथा स्यात्, अपि च संस्कृत भाषायाः सामान्य रूपे महत्त्वं, तत्रापि विशिष्य संस्कृत गद्यस्य महत्त्वं किम् अस्ति, अपि च एतस्य गद्यस्य प्रयोगः वर्तमान समसामयिक संदर्भे समाज संदर्भे कथं कर्तुं शक्यते इति चिन्तनं प्रमुखम् अस्ति, प्रमुख रूपे वर्तते खलु। तत्र शोध माध्यमेन देशहिताय कार्यं कर्तुं शक्यते। मुख्य रूपे संस्कृत इत्यत्र विविध विषयक ग्रंथाः वर्तन्ते। यत्र कोर्ट एपिक्स, हिस्टोरिकल एपिक्स, भक्ति ग्रंथ, भक्ति गीताश्रिताः ग्रंथाः, एवमेव कथा ग्रंथाः, नीति ग्रंथाश्च। न केवलम् एतावदेव, अपि च विज्ञान जन्य साइंटिफिक लिटरेचर अपि तत्र भवन्ति। तत्र युद्धशास्त्रम्, अलङ्कारशास्त्रम्, तत्र संगीतशास्त्रम्, छंद विचार चर्चा, एवं प्रकारेण नाना ग्रंथानां तत्र समावेशो भवति, तत्र गद्यमयं पद्यमयं च विषयवस्तु रूपे द्रष्टुं शक्यते। अतएव गद्य शिक्षण कक्षा आवश्यकी अस्ति इति मन्ये। गद्यस्य जनसामान्य निमित्तं किम् उपादेयत्वम् अस्ति इति प्रश्नश्चेत्, गद्ये मूल रूपे तथ्यानां सर्वमान्य भाषा द्वारा यथावत् प्रस्तुतीकरणम् इति एव ग्रन्थस्य लक्ष्यं भवति। अतएव ग्रन्थस्य गद्यस्य जनसामान्य निमित्तम् उपादेयत्वं स्पष्टम् एव। संस्कृत गद्य काव्यस्य वैशिष्ट्यं पश्यामश्चेत्, तत्र अतिविस्तृत रचना समयः, व्यापकं क्षेत्रं, विशालत्वं, विविधत्वं, मौलिकत्वं, गांभीर्यं, औत्कृष्ट्यं, पंथ निरपेक्षत्वं प्रभृति संस्कृत गद्य काव्यस्य वैशिष्ट्य रूपे द्रष्टुं शक्यते।
सम्प्रति गद्य शिक्षणस्य औचित्यं किम्? एषः प्रश्नश्चेत् व्यावहारिक जीवने व्यवहर्तव्यं, तत्र शब्दानां प्रयोगः कथं स्यात्, वर्तनी कीदृशी स्यात्, कुत्र अर्थपरिवर्तनं भवति, कस्मिन् संदर्भे कस्य उपसर्गस्य प्रयोगो भवति, ज्ञानार्जनस्य साधनं भवति गद्यमयं साहित्यं, भाषागत दक्षता निमित्तम् अपि गद्यम् आवश्यकं भवति, गद्य शिक्षणम् आवश्यकं भवति, व्याकरण सम्यक् भाषा प्रयोग निमित्तम् अपि गद्य साहित्यम् आवश्यकं भवति। एवमेव भावात्मक विकासार्थम् अपि गद्य शिक्षणम् अत्यन्तं महत्वपूर्णं भवति। कदाचित् इदमेव कारणं शिक्षानीति, अत्र शिक्षानीति द्वयं वर्तते खलु। शिक्षानीतिः उभयत्र भाषायाः शिक्षणम् आवश्यकम् अस्माभिः आचार्यैः निर्धारितम्। तदनन्तरं गद्यस्य शिक्षणस्य औचित्यं व्याकरणसम्मत भाषा प्रयोग निमित्तं शब्दसौष्ठव निमित्तम् एतत् सर्वं भवन्तः जानन्ति एव। तदनन्तरं गद्य शिक्षण विधयः के सन्ति, तत्र अर्थकथन प्रणाली द्वारा, व्याख्यान प्रणाली द्वारा, विश्लेषण प्रणाली द्वारा, समीक्षा प्रणाली भवति, अपि च संयुक्त प्रणाली भवति। एते भवन्ति केन प्रकारेण गद्य शिक्षणं भवेत् इति। सम्प्रति द्वितीयः प्रभागः गद्यपदस्य व्युत्पत्तिः। गदधातौ वक्तायां वाचि तत्र यत् प्रत्ययपूर्वकं गद्यपदस्य व्युत्पत्तिः क्रियते। अत्र आशयः भवति मानवानाम् अभिव्यक्ति प्रक्रिया इति। भिन्न भिन्न ग्रन्थेषु गद्य संदर्भे भिन्न भिन्न रूपे व्याख्यानं प्रदत्तम् अस्ति। कुत्रचित् अनियताक्षरावसानां यजुः, गद्यात्मकं यजुः, मीमांसायां भिन्न रूपे अस्ति। एवमेव काव्यानुशासने भिन्न रूपे वर्तते खलु। तत्र प्रथमः प्रश्नः समागच्छति, गद्य काव्यस्य उत्पत्तिः कथं भवति? तत्र गद्य काव्यस्य उत्पत्तिः प्रथमः विकल्पः वर्तते खलु, लोकद्वारा अभवत् गद्य काव्यस्य उत्पत्तिः। द्वितीयं मतम् अस्ति ग्रीक रचनाभ्यः एव गद्य काव्यस्य उत्पत्तिः अभवत्। तृतीयं मतम् अस्ति एषा प्रक्रिया स्वाभाविकी अस्ति। यथा पद्यस्य उत्पत्तिः अभवत् पद्यकाव्यस्य, तद्वदेव गद्यकाव्यस्य अभवत्। किन्तु लोककथा द्वारा इति विशेष रूपे अवगन्तुं शक्यते, मन्तुं शक्यते इति अस्ति। गद्यकाव्यस्य विकासः कथं भवति? तत्र पश्यतु, प्रारम्भे आदौ अपादः पदसन्तानो गद्यमाख्यायिका कथा काव्यानुशासने कण्डी कथयति। तत्रैव गद्यं कवीनां निकषं वदन्ति इति बाणभट्टस्य ग्रन्थे अस्य उक्तेः प्रस्तुतीकरणं द्रष्टुं शक्यते। तत्र विशेष रूपे आदौ एव बाणभट्टद्वारा यत् निर्दिष्टम् आसीत् तत् अस्माभिः दृष्टम् अस्ति। दृष्टम्। गद्यस्य विकासक्रमः कदाचित् एवं द्रष्टुं शक्यते। वैदिक गद्यम्
आदौ यजुर्वेदे द्रष्टुं शक्यते। तदनन्तरं वेदांगेषु पौराणिकग्रन्थेषु तदनन्तरं सूत्रग्रन्थेषु भाष्यग्रन्थेषु साहित्यग्रन्थेषु शिलालेखेषु च अर्वाचीनग्रन्थेषु तस्य अध्ययनं भवन्तः पूर्वमेव कृतवन्तः सन्ति। तत्र आधुनिकगद्यकाव्यानां चर्चा आसीत्। सम्प्रति संगणकीय संस्कृतम् एतत् सन्दर्भे संगणक संबद्धं गद्यमपि द्रष्टुं शक्यते। एतत् सन्दर्भे अपि चिन्तनीयम् अस्ति। एवं प्रकारेण गद्यकाव्यस्य क्रमशः निरन्तरं विकासं द्रष्टुं शक्यते। सम्प्रति तृतीय प्रभागे गद्यस्य किं स्वरूपम् इति प्रश्नश्चेत् आचार्य विश्वनाथेन साहित्यदर्पणे षष्ठे परिच्छेदे कथयति काव्यं द्विधा वर्तते दृश्यकाव्यं श्रव्यकाव्यं च। तत् श्रव्यकाव्यं पुनश्च द्विधा मन्तुं मन्यते पद्यमयं गद्यमयं च। आचार्यदण्डी काव्यं त्रिधा स्वीकरोति गद्यकाव्यं पद्यकाव्यं मिश्रकाव्यं च। आचार्य विश्वनाथः साहित्यदर्पणे एव तत्र कथयति तत् गद्यकाव्यं चतुर्धा स्वीकर्तुं शक्यते। वृत्तगन्धोज्झितं मुक्तं वृत्तगन्धोज्झितं गद्यं मुक्तकं वृत्तगन्धि च भवेदुल्क उत्कलिका प्रायं चूर्णकं च चतुर्विधम् आद्यं समासरहितम् आद्यं नाम मुक्तकम् आद्यं समासरहितं वृत्तभागयुतं परं द्वितीयं उत्कलिका प्रायं परम अन्य दीर्घ समासाढ्यम नाम द्वितीयं वृत्तगन्धि तृतीयं उत्कलिका प्रायं तुरीयं चाल्प समासकम तुरीयं नाम चूर्णकम समासा अल्प समासकम। तदनन्तरं एकैकशः एतेषां व्याख्यानं करोति स अपि च उदाहरणं च ददाति। तदनन्तरं कथायामपि सरसत्वं यद्भवति तत् गद्यैः एव निर्मितं भवति इति अङ्गीकरोति। स कथयति कथायां सरसं वस्तु गद्यैरेव विनिर्मितं क्वचित् अत्र भवेद् आर्या क्वचित् वक्त्रापवक्त्रके आदौ पद्यैर्नमस्कारः खलादेर्वृत्तिकीर्तनम्। अस्य उदाहरणं स्पष्टरूपे कादम्बर्यां द्रष्टुं शक्यते। तदनन्तरम् आचार्यः विश्वनाथः आख्यायिका संदर्भे चर्चां प्रस्तौति। कथयति आख्यायिका कथा पश्चात् कवेर्वंशानुकीर्तनम् अस्याम् अन्यकवीनां च वृत्तं पद्यं क्वचित् क्वचित् कथांशानां व्यवच्छेद आश्वास इति वध्यते आर्यावक्त्रावक्त्राणां छदसांशेन केनचित् अन्यापदेशेन श्वासमुखे भाव्यर्थ सूचनम्। स उदाहरण रूपे प्रस्तौति हर्षचरितम् इति। तत्र आख्याननादयश्च कथाख्यायिकयोरन्तर्भावान् न पृथक् उक्ताः इति कथयति। स कथयति आख्यायिकायाम् एव आख्यानम् एतादृशी कथा अपि अत्रैव अन्तर्भूता भवन्ति। यथा उदाहरण रूपे पंचतंत्र प्रभृतयः। अपि च कुत्रचित् चम्पू इत्यस्य चर्चा भवति
गद्यपद्यमयानि चंपू काव्यानि गद्यपद्यमयं काव्यं चंपू इत्यभिधीयते यथा देशराजचरितम् इति उदाहरति। एवमेव गद्यपद्यमयी राजस्तुतिर्विरोधम् उच्यते, तथा उदाहरणं ददाति विरुद्धमणिमाला। करम्भकमपि भाषा विविध आभिर्विनिर्मितम्। तत्र अन्येपि जे केचन सन्ति ते अत्रैव एतेषां येषु भेदेषु एव परिगणयितुं शक्यन्ते। सम्प्रति गद्यकाव्यस्य भेदाः अस्मात् पूर्वमेव अस्माभिः दृष्टम्, अपि च अनन्तरं पश्यामः। अग्निपुराणे, काव्यादर्शे, काव्यालंकारे, साहित्यदर्पणे, अमरकोशे गद्यकाव्यस्य भेदानां परिगणनं कृतम् अस्ति। तत्र आचार्य विश्वनाथः चतुर्विधं गद्यं स्वीकरोति। तत्र आचार्य विश्वनाथः कथयति, यथा पूर्वमेव चर्चा जाता अस्ति, चतुर्विधं गद्यं भवति। मुक्तकं, वृत्तगन्धे, उत्कलकाप्रायं, चूर्णकम् इति च। तदनन्तरम् पुराणकारः पञ्चविधं गद्यं स्वीकरोति। तत्र स कथयति, कथा भवति, खण्डकथा भवति, परिकथा भवति, आख्यायिका भवति, कथानिका भवति। अत्र हेमचंद्र, एतत् संदर्भे एव अहं चर्चां कर्तुम् इच्छामि। हेमचंद्रः 11 विधां कथां स्वीकरोति। स कथयति उपाख्यानम्, आख्यानं, निदर्शनं, प्रवल्लिका, मंथलिका, मणिकुल्या, परिकथा, खंडकथा, सकलकथा, उपकथा, बृहत् कथा इति। तदनन्तरं विविध ग्रंथेषु ग्रंथलेखन शैली दृश्यते। तत्र वैदिक वाङ्मयं तत्र मुख्य रूपेण कृष्ण यजुर्वेदे, तत्र तैत्तिरीय संहितायां द्रष्टुं शक्यते। काठक संहितायां च तत्र चर्चा वर्तते खलु। मैत्रायणी संहितायां चर्चा गद्यस्य प्रयोगो दृश्यते। शुक्ल यजुर्वेदे विशिष्य 24 अध्याये, 49 अध्याये, अपि च अथर्ववेदे गद्यप्रयोगः विशिष्य रूप द्रष्टुं शक्यते। यथा उदाहरणं प्रदत्तमस्ति। एवमेव एतत् उदाहरणं तैत्तिरीय संहितायाः प्रथमे काण्डे प्रथमः प्रपाठकः यः अस्ति ततः उदाहरणं स्वीकृतम् अस्ति। एवमेव शुक्लयजुर्वेदे यदस्ति तस्य उदाहरणं प्रदत्तम् अस्ति। शुक्लयजुर्वेदे 49 अध्यायस्य उदाहरणं वर्तते खलु। अत्र द्रष्टुं शक्यते यत् सामान्यरूपे पद्यवत् मन्त्रवत् एव दृश्यते, किन्तु एतत् गद्यरूपे अस्ति, न तु पद्यरूपे अस्ति इति। तदनन्तरम् अथर्ववेदे अपि तादृशी एव स्थितिः अस्ति। तत्र अत्र विविध मंत्रेषु छंद परिगणनम् अपि वर्तते एव, किन्तु एतत् गद्यरूपे अस्ति इति मन्यते आचार्यैः। उपवेदेषु वयं सर्वे जानीमः, आयुर्वेदः, धनुर्वेदः, गन्धर्ववेदः, स्थापत्यवेदश्च भवन्ति उपवेदाः। आयुर्वेदे चरक संहितायाः, भावप्रकाशस्य भेद संहितायाः, सारंगधर्प संहितायाः, सुश्रुत संहितायाः प्रभृति एतेषां ग्रन्थानां समावेशो भवति। आयुर्वेदे राजनिघण्टु प्रभृति ग्रन्थानां तत्र अन्यतिः भवति। किन्तु धनुर्वेदे येषां ग्रन्थानां अन्यतिः अस्ति ते गद्याश्रिताः न भवन्ति।
एवमेव स्थापत्यवेदे येषां ग्रन्थानाम् अन्वितिः अस्ति ते गद्याश्रिताः न सन्ति। गान्धारवेदे नाट्यशास्त्रं सङ्गीतरत्नाकरश्च वर्तेते, किन्तु एतौ अपि पद्यग्रथितौ एव स्तः। वेदभाष्य संदर्भे चिन्तनं कुर्मश्चेत् तत्र मूलरूपे श्रीमद्दयानंद सरस्वती स्वामिना निर्मितम् आर्य भाषा संस्कृत आर्य भाषाभ्यां समन्वितं तत्र ऋग्वेद भाष्यं दृश्यते। तस्य प्रथममण्डलस्य उद्धरणम् अत्र प्रस्तुतम् अस्ति। एवमेव पौराणिक साहित्ये विशिष्य रामायणाश्रिता कथासु सृष्टि विषयक चर्चासु महाभारताश्रित कथासु भागवत पुराणाश्रित कथासु विष्णु पुराणाश्रित कथासु गद्य काव्यानि द्रष्टुं शक्यन्ते। अत्र महाभारतस्य वर्तते खलु यत्र विशिष्य एकैकशः व्यक्तित्व संदर्भे अनेके ग्रन्थाः समुपलब्धाः सन्ति। तदाधारीकृत्य तत्र गद्य रूपे द्रष्टुं शक्यते। नाटकानि सन्ति, गद्यकाव्यानि सन्ति, यथा कर्ण आश्रित्य कर्णभारं मुख्य रूपे वर्तते। दुर्योधनादि आश्रित्य किरातार्जुनीयं तत्र तस्य व्याख्याग्रन्थाः ये सन्ति गद्यरूपे एव भवन्ति। एवमेव अनेके ग्रन्थाः सन्ति यदा अनेके जनाः सन्ति अत्र पात्ररूपे याम् आधारीकृत्य ग्रन्थानां प्रणयनं जातम् अस्ति। एवमेव भाष्यग्रन्थेषु पातञ्जल महाभाष्ये, शावर महाभाष्ये, शारीरिक भाष्ये, वेदभाष्य भूमिकायां तत्र मुख्यरूपे गद्यस्य समुपलब्धिः दृश्यते। तथा अत्र महाभाष्यस्य उद्धरणं द्रष्टुं शक्यते। तत्र सरलरीत्या तत्र गद्यस्य प्रयोगो दृश्यते। तत्र क्लिष्ट गद्यानां प्रयोगो सामान्यतया नैव वर्तते खलु। एवमेव धन्यालोके अभिनवगुप्तटीकासु एवमेव अन्यान्य ग्रन्थेषु काव्यमीमांसायां तत्र काव्यप्रकाशे विविध ग्रन्थे शास्त्रीय ग्रन्थेषु साहित्य शास्त्रीय ग्रन्थेषु भवन्तः द्रष्टुं शक्नुवन्ति। अत्र ध्वन्यालोकस्य अत्र उदाहरणं द्रष्टुं शक्यते। एवमेव साहित्यिक ग्रन्थानां सूचना कात्यायन पतंजलि द्वारा प्राप्यते। यथा वासवदत्तायाः चर्चा प्राप्यते सुमनोत्तरा भैमरथी। अपि च अवन्ति सुन्दरी कथायां भिन्न भिन्न ग्रन्थेषु अन्येषां ग्रन्थानां चर्चा प्राप्यते। यथा अवन्ति सुन्दरी कथायां मनोवती इति ग्रन्थस्य उद्धरणं प्राप्यते। तिलकमञ्जर्यां तरङ्गवती इति ग्रन्थस्य गद्यग्रन्थस्य उद्धरणं गद्यप्रयोगो दृश्यते। सूक्तिमुक्तावल्याम् आश्चर्यमञ्जरी इत्यस्य सन्दर्भः प्राप्यते। हर्षचरितम् इत्यत्र भट्टार हरिश्चन्द्रस्य उद्धरणं प्राप्यते। एवमेव विविध ग्रन्थेषु अपि भिन्न भिन्न ग्रन्थानाम् उद्धरणं प्राप्यते ये सम्प्रति अनुपलब्धाः सन्ति। एवमेव नीति कथा साहित्ये यथा पूर्वमेव आदौ एव अस्माभिः चर्चितम् आसीत् तत्र ग्रन्थानां समुपलब्धेः भवति। विशेषरूपे पंचतंत्रे तत्र व्यावहारिक शिक्षार्थं तत्र गद्य पद्य शैल्यां तत्र व्याख्यानं वर्तते।
तत्र व्यवहारस्य राजनीतिः वा शिक्षणं तत्र प्राप्यते। रोचकपूर्णाः साहसपूर्णाः कथासङ्ग्रहाः तत्र सन्ति। तत्र पशवः पक्षिणः पात्राणि सन्ति। एवं प्रकारेण द्रष्टुं शक्यते। भिन्न भिन्न रूपे भिन्न भिन्न विषयवस्तूनां तत्र चर्चा वर्तते खलु। हितोपदेशः तत्र वर्तते। एवमेव बौद्ध साहित्ये जातकेषु नीतिकथानां सन्दर्भः प्राप्यते। तदनन्तरं वासवदत्ता आचार्य सुबन्धु निर्मित वासवदत्तायाः परिचयः प्राप्यते। तत्र वैशिष्ट्यं भवति प्रत्यक्षरश्लेषमयं प्रबन्धं वर्तते खलु, प्रबन्धः अस्ति खलु। कवीनाम् अगलद्दर्पो नूनं वासवदत्तया शक्तिय पाण्डुपुत्राणां गतया कर्णगोचरम्। तत्र वासवदत्तायाः भाषाशैली अत्यन्तं सरलं अत्यन्त सरला अस्ति। पश्यतु यत्र शासति धरणिमण्डलं छलनिग्रह प्रयोगावादिषु नास्तिकताचारवाक्येषु नियोगेषु परिवादो वीणासु एवं द्रष्टुं शक्यते। एवमेव अन्यत्र पश्यतु क्वचित् तत्र सारल्यं वर्तते, क्वचित् तत्र काठिन्यं वर्तते। पश्यतु तत्र उदाहरणद्वयं वर्तते खलु। उपनिषदमिव आनन्दमेकमुद्योतयन्तीं द्विजकुलस्थितमिव चारु चरणां विन्ध्यगिरिश्रयमामिव सुनितम्बां तारामिव गुरुकलत्रयोपशोभितां शतकोटिमुष्टिमिव मुष्टिग्रस्यमामध्यम्। एवं प्रकारेण अन्यत्र पश्यतु कन्दर्पकेलिसम्पलम्पट लाटी ललाट लुलितालक धम्मिल भार वकुल कुसुम परिमल मेल समृद्ध मधुरिमा गुणः। इस प्रकारेण द्रष्टुं शक्यते। दशकुमार चरितं पश्यतु। दण्डी अस्य प्रणेता वर्तते खलु। तत्र यथा भवन्तः जानन्ति एव पूर्वपीठिकायाम् अत्र पंच उच्छ्वासानां समाकलनं भवति। एवमेव अष्ट उच्छ्वासात्मकं दशकुमारचरितं भवति। एवं प्रकारेण भवान् द्रष्टुं शक्नोति। तत्र दशकुमार नाम्ना एव दशकुमारचरितम् इति अभिधानम् अस्ति। अत्र यथा भवन्तः जानन्ति एव राजवाहनः सोमदत्तः, पुष्पोद्भवः, अभारवर्मा प्रभृतयः। तत्र अपि एतादृशी एव स्थितिः अस्ति। तत्र भवान् पश्यतु तेषु जीवत्सु नववर्षाणि 12 दशशताक्ष क्षीणसारं सस्यम् औषधयो वन्ध्या न फलवन्तो वनस्पतयः क्लीवाः मेघाः क्षीणस्रोतसः स्रवन्त्यः पङ्कशेषाणि पल्लवानि निर्निस्यन्दान्त्युत्समण्डलानि विरलीभूतं कन्दमूलम् अविहीना कथा गलिता कल्याणोत्सवक्रियाः बहुमूलानि तस्करकुलानि। एवं प्रकारेण सरलरीत्या श्लेषमाध्यमेन अत्र द्रष्टुं शक्यते। एवमेव अवन्ती सुन्दरी कथायां द्रष्टुं शक्यते। आचार्यः बाणभट्टः गद्यसन्दर्भे निकषं प्रस्तौति। तत्र यथा पूर्वं चर्चितम् आसीत् तथैव अत्र पश्यतु। आसीदशैष नरपतिशिरस्समभ्यर्चित शासन पाकशासन इवापरः चतुर्दशि माला मेखला भूभर्ता प्रतापानुरागमनत् समस्त सामंत चक्रः चक्रवर्ती लक्षणोपेतः चक्रधरैव करकमलोपलक्ष्यमाण शंख चक्र लांछनः हर इव जितमन्मतः गुह इवाप्रतिहत शक्तिः कमलयेनो योनिरिविमानी कृतराजहंस मंडलः जलधिरिव लक्ष्मी प्रसूते गंगा प्रवाह इव भागीरथ वृत्तः रविरिव प्रतिदिवसोदयमानोदयः मेरुरिव सकल जीवोप मान प्रातवच्छायः दिग्गजैवापन इवानवरत् प्रवृत्तदानार्दी कृतकरः कृतामहाश्चर्याणाम् आहर्ता कृतूनां
आदर्श सर्वशास्त्राणाम् उत्पत्तिकलानां कुलं भवनं गुणानाम् आगम काव्यां मृतरसानाम् एवं प्रकारेण द्रष्टुं शक्नुमः। एवमेव शुनासोपदेशे सामान्य रूपे द्रष्टुं शक्यते। तत्र पुनः हर्षचरिते भगवान् पश्यतु अस्य अत्र वीररसस्य प्राधान्यं भवति। तत्र यथा भवन्तः जानन्ति एव अष्टचत्वासु विभक्तः वर्तते, सा आख्यायिका वर्तते खलु। अत्रापि कुत्रचित् तच्छ्रुत्वा सरस्वती पुनरचिन्तयत् अहमिव अनेन पुनर्नियुक्ता भवतु मानयामि मुनिर्वचनम् इत्युक्त्वा उत्थाय एवं प्रकारेण द्रष्टुं शक्यते। कुत्रचित् अन्ते वयं पश्यामश्चेत् नलचम्पू सन्दर्भे त्रिविक्रम भट्टस्य सप्तोच्छ्वासेषु किन्तु पूर्णः ग्रन्थः वर्तते खलु। तदनन्तरं शिवराज विजयम् इति तु वर्तमान समये एव ऊनविंशतिशताब्द्यां एतस्य अवस्थितिः वर्तते खलु। किन्तु राष्ट्रभक्तिपूरितः ग्रन्थः वर्तते खलु शिवराज विजयम् इति। तत्र पश्यतु रात्रिर्गमिष्यति भविष्यति सुप्रभातम् इति सामान्यरूपे चर्चा तक द्रष्टुं शक्यते। तदनन्तरम् अभिलेखेषु गद्यग्रन्थाः द्रष्टुं शक्यते। यथा रुद्राद्दामन् इत्यस्य गिरनारविलेखं पश्यतु। स्फुट लघु मधुर चित्रकान्ति शब्द समयोदारालंकृत गद्य पद्य प्रयोग निपुणो नमो प्रमाणोन्मानस्वर गति वर्ण सार तत्वादिभिः एवं प्रकारेण। एवमेव हरिशेन कृत प्रयाग प्रशस्त्यां द्रष्टुं शक्यते। तस्य विविध समरसतावत् अवतरण दक्षस्य पृथिव्याम् अप्रतित रथस्य प्रकार द्रष्टुं शक्यते। पंचमे प्रभावे सम्प्रति विश्लेषणं प्रस्तूयते। तत्र यदि वैदिक पौराणिक गद्ययोः तुलना क्रियते चेत् उभयत्र लघुबन्ध प्रयोगः दृश्यते, आर्षरूप प्रयोगो दृश्यते, प्रसादमयी शैली दृश्यते, आलंकारिक भाषा प्रयोगः दृश्यते। तत्र पूर्वम् अपि उक्तम् आसीत्, तत्र द्विधा शैली आसीत्। अस्तु, तदनन्तरं यदि भाष्यग्रन्थेषु पश्यामश्चेत् पातञ्जल महाभाष्ये तत्र लघुबन्ध प्रयोगः दृश्यते, सावरभाष्ये प्राञ्जलत्वं दृश्यते, शारीरिक भाष्ये गभीरबन्ध प्रयोगः, एवमेव वेदभाष्य भूमिकायां गभीरबन्ध प्रयोगः दृश्यते। शास्त्रीय ग्रन्थेषु काव्यमीमांसायां ध्वन्यालोके अभिनवगुप्त टीकासु साहित्य दर्पणे काव्यप्रकाशे सरल सहज गद्य प्रयोगो दृश्यते। साहित्य ग्रंथेषु वासवदत्तायां स्मृणोत्तर भैमरथी प्रभृति ग्रंथेषु तत्र वैशिष्ट्यं भवति। समस्तपदानां बाहुल्यं दृश्यते, ललितपदानाम् आधिक्यं दृश्यते, अलङ्काराणाम् आधिक्यं दृश्यते, नीतिगुणानां मण्डलप्रयोगो दृश्यते। एवमेव स्फुटग्रन्थ प्रयोगसन्दर्भापि प्राप्यते। एषा चर्चा कृता अस्ति पूर्वमेव। परवर्ते संस्कृत गद्यकाव्य परंपरायां कथा मुक्तावली मंदार मंजरी प्रबंध मंजरी प्रभृतयः अनेके ग्रन्थाः तत्र वर्तन्ते खलु। तत्र तकनीक दृशा शोध संभावना कथं भवेत् इति यत् किमपि अस्माभिः चिन्त्यते तत्सर्वं यदि व्यवहारे नागच्छति तर्हि तत्र उपादेयत्वं किमपि न भवति। एतदर्थं तत्र अस्ति अवश्यमेव अस्माकम् अधीतिबोधाचरण प्रचारणः इति एव भवेत् इति। तत्र पश्यामश्चेत् एका परियोजना आसीत्, तत्र विविध मुख्य संस्थानद्वारा कार्याणि अनुष्ठितानि आसीत्, कार्यम् अनुष्ठितम् आसीत्। तत्र चतुर्वर्षात्मकम् आसीत्। तत्र किमपि कार्यमपि अभवत्। तत्र विशिष्य संक्षेपरामायणम् अपि च पञ्चतन्त्रादिक एतेषाम् उपस्थापनमपि, किन्तु एतत् सर्वं पद्यरूपे एव अभवत्। किन्तु अनन्तरं गद्यसन्दर्भे किं किं जातं तु संस्कृतसंवाचकप्रयोगः अपि च एतत् बहु सम्यक् अस्ति। तत्र यत् भवान् ददाति तस्य अनुवाचनं करोति इति
अत्र केन प्रकारेण अर्थावबोधः स्यात् इति स्पष्टरूपे अत्र द्रष्टुं शक्यते। अनन्तरं वयं किं किं कर्तुं शक्नुमः एतत् सन्दर्भे गद्यपाठकनिर्माणं कर्तुं शक्नुमः। विविध गद्यग्रन्थानां PDF रूपे अन्तर्जालप्रस्तुतिः भवितुम् अर्हति। विविध गद्यग्रन्थानां यूनिकोड रूपे अन्तर्जालीय प्रस्तुतिः भवितुम् अर्हति। एकत्र समस्तग्रन्थानां सूचना यथा स्यात्। लघुवृत्ति चित्र आरेख निर्माणं कथं भवितुम् अर्हति। वृत्तचित्र कार्टून् रूपे निर्माणं कथं भवितुम् अर्हति। गद्यग्रन्थानां ध्वन्यङ्कितग्रन्थरूपे उपस्थापनं कथं भवेत्। गद्यांशशः अनुदितस्वरूपं कथं प्राप्तुं शक्यते। गद्यकाव्याश्रितग्रन्थानां सर्च इंजन रूपे निर्माणं कथं भवितुं शक्यते इति सर्वं द्रष्टुं शक्यते। सम्प्रति भवदीयः कालः अस्ति।